ॐ नमो भगवते वासुदेवाय। नवमः स्कन्धः अथ सप्तमोऽध्यायः। श्रीशुक उवाच मान्धातुः पुत्रप्रवरो योऽम्बरीषः प्रकीर्तितः पितामहेन प्रवृतो यौवनाश्वश्च तत्सुतः हारीतस्तस्य पुत्रोऽभून् मान्धातृप्रवरा इमे नर्मदा भ्रातृभिर्दत्ता पुरुकुत्साययोरगैः तया रसातलं नीतो भुजगेन्द्रप्रयुक्तया गन्धर्वानवधीत्तत्र वध्यान् वै विष्णुशक्तिधृक् नागाल्लब्धवरः सर्पा दभयं स्मरतामिदं त्रसद्दस्युः पौरुकुत्सो यो नरण्यस्य देहकृत् हर्यश्वस्तत्सुतस्तस्मा दरुणोऽथ त्रिबन्धनः तस्य सत्यव्रतः पुत्रस्त्रिशङ्कुरिति विश्रुतः प्राप्तश्चाण्डालतां शापात् गुरोः कौशिकतेजसा सशरीरो गतः स्वर्गमद्यापि दिवि दृश्यते पातितो वाक्शिरा देवैस्तेनैव स्तम्भितो बलात् त्रैशङ्कवो हरिश्चन्द्रो विश्वामित्रवसिष्ठयोः यन्निमित्तमभूद्युद्धं पक्षिणोर्बहुवार्षिकं सोनपत्यो विषण्णात्मा नारदस्योपदेशतः वरुणं शरणं यातः पुत्रो मे जायतां प्रभो यदि वीरो महाराज तेनैव त्वां यजे इति तथेति वरुणेनास्य पुत्रो जातस्तु रोहितः जातः सुतो ह्यनेनाङ्ग मां यजस्वेति सोऽब्रवीत् यदा पशुर्निर्दशः स्यादथ मेध्यो भवेदिति निर्दशे च स आगत्य यजस्वेत्याह सोऽब्रवीत् दन्ताः पशोर्यज्जायेरन्नथ मेध्यो भवेदिति जाता दन्ता यजस्वेति स प्रत्याहाथ सोऽब्रवीत् यदा पतन्त्यस्य दन्ता अथ मेध्यो भवेदिति पशोर्निपतिता दन्ता यजस्वेत्याह सोऽब्रवीत् यदा पशोः पुनर्दन्ता जायन्तेऽथ पशुः शुचिः पुनर्जाता यजस्वेति स प्रत्याहाथ सोऽब्रवीत् सान्नाहिको यदा राजन् राजन्योऽथ पशुः शुचिः इति पुत्रानुरागेण स्नेहयन्त्रितचेतसा कालं वञ्चयता तं त मुक्तो देवस्तमैक्षत रोहितस्तदभिज्ञाय पितुः कर्म चिकीर्षितं प्राणप्रेप्सुर्धनुष्पाणिररण्यं प्रत्यपद्यत पितरं वरुणग्रस्तं श्रुत्वा जातमहोदरं रोहितो ग्राममेयाय तमिन्द्रः प्रत्यसेधत भूमेः पर्यटनं पुण्यं तीर्थक्षेत्रनिसेवनैः रोहितायादिशश्चक्रः सोऽप्यरण्ये वसत्समाम् एवं द्वितीये तृतीये चतुर्थे पञ्चमे तथा अभ्येत्याभ्येत्य स्थविरो विप्रो भूत्वा वृत्रः षष्ठं संवत्सरं तत्र चरित्वा रोहितः पुरीम् उपव्रजन्नजीगर्ता
दक्रीणान्मध्यमं सुतं सुनः सेपं पशुं पित्रे प्रदाय समवन्दत ततः पुरुषमेधेन हरिश्चन्द्रो महायशाः मुक्तोदरो यजद्देवान् वरुणादीन् महत्कथः विश्वामित्रो भवत्तस्मिन् होता चाध्वर्युरात्मवान् जमदग्निरभूद्ब्रह्मा वसिष्ठो यास्य सामगः तस्मै तुष्टो ददाविन्द्रः सातकौम्भमयं रथं सुनः सेपस्य माहात्म्यमुपरिष्टात् प्रचक्षते सत्यसारां धृतिं दृष्ट्वा सभार्यस्य च भूपतेः विश्वामित्रो भृशंप्रीतो ददावविहतां गतिं मनः पृथिव्यां तामद्भिस्तेजसापो निलेन तत् खेवायुं धारयस्तच्च भूतादौ तं महात्मनि तस्मिन् ज्ञानकलां ध्यात्वा तया ज्ञानं विनिर्दहन् हित्वा तां स्वेन भावेन निर्वाणसुखसंविदा अनिर्देश्याप्रतर्केण तस्थौ विध्वस्तबन्धनः। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे हरिश्चन्द्रोपाख्यानं नाम सप्तमोऽध्यायः। श्रीकृष्णार्पणमस्तु।